शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणीं विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदगी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अथ श्रीमन्नारायणीयम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परं ब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् चतुर्थं दशकम् अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् च। कल्यतां मम कुरुष्व तावतीं कल्यते भवतुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढं दादिभिर्यमै प्राप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजात्यमपि वा भवत्पराः। तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तथापहृत्यात्महे भवतुपासनोन्मुखाः। अस्फुटेव पुषिते प्रयत्नतः धारयेम दिशनां मुहुर्मुहुः। तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वया नियता स्वदाश्रयाः। ध्यायतां सकलमूर्तिमीदृशी उन्मिषन् मधुरथा हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते। तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रितः पुनरतः परिच्युतौ आरभे महि च धारणादिकम्। इत्थमत्यसन निर्भरोल्लस तत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम सुखनारदादिवत्। त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्ष रसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यज सुषुम्नया शनैः लिङ्गतेऽहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायण जुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् दृढपदान्तमीयते आस्थितोत्तमः रालये यदा शेषवक्त्रदहनोष्म नार्द्यते ईयते भवतु पाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽर्थवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते तद्विभिद्य जगदण्डमोजसा तस्य चक्षिति पयो महो निलद्यो महत्प्रकृति
सप्तकावृत्तिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगदिनीदृशि व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भगत् सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट् पुरुषोत्पत्तिवर्णनं व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रे स्थितिः तत्रैकत्वमशिष्यथा किल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवः विश्वं च कार्यौ विभो चिल्लीलारतिमेयुति त्वयि तदा निर्लीनता माययुः तेषान्नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मनातिष्ठताम् नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः एवं च द्विपुरार्धकालविगता वीक्षांसि तृक्षात्मिकाम् बिभ्राणे त्वयि शुक्षुभे त्रिभुवनीं भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायाक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधितात् भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् तत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधः महत्तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसाविति भवान् न भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा पाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्र शारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्य वृत्त्यन्वितं तच्चान्तःकरणौ विभो तव बलात् तत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्ताम सांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योम ततः ससर्जित विभो
स्पर्शन्ततो मारुतं तस्माद्रूपमतो महोत्थचरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्याद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नो चेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तथा एवं नानाविधसृक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डौ व्यदाः अण्डन् तत्खलु पूर्वसृष्टिसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्च दुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैः करपादमूर्धनि वहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपतमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षष्ठं दशकं विराट् देहस्य जगतात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोध्वदेशमपि देवरसा तळन्ते पुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमतो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणि ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं चिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरव्यन्यैर्निबद्ध वपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलन्दृहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कडाक्षमोक्षः कर्णौ दिशोऽस्वि युगलन्तव नासिके द्वे लोभत्रपे च भगवन् नदरोत्तरोष्ठौ तारागणाश्च दशना समनश्च दंशाम् मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरघणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्म देवः पृष्टन् स्वधर्म इह देव मनस्सु धांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्षम् कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये क्षेपः
प्रजापतिरसौ वृषणौ च मित्रः संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिधौ वपुर निर्वचनीयमीशः ईदृग् ईदृग्जन्म ईदृग्जन्मयवम् ईदृग्जन्मयवपुस्तव कर्मभाजाम् कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगत् रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं चंसन्ति हिरण्यगर्भमखिलत्रैलोक्य जीवात्मकं यो भूत्पितरजो विकार विहसन् नानातिसृक्षारसः सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्य मानस्वयं बोधं कल्वनवाप्य विश्वविषयम् चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतां पतेतपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवस्तुतिचुखां कुर्वस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दीक्षूद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठ मेघाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोह साध्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामा वदा तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलम् वैकुण्ठरूपं जयेत् नानादिव्य वधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजशौरभैककुतुकाल्लक्ष्मी
स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते विजय निजपते तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद् या कल्पदीप्ता दीव्राकृतिः श्रीवत्साङ्गितमातकौस्तुभ कौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशान्तवरूपमैक्ष विदिस्तत्ते विभो भातु मे कालाम्बोदकलाय कोमलरुचि चक्रेण चक्रन्दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगधारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुष्टुष्टिकरौ वपुस्त्वविभो मद्रोगमुद्वासयेत् दृष्ट्वा संवृध सम्भ्रमत्कमलभूत् त्वत्पादपातोरुहे हर्षावेशवशौ वधो निपतितः प्रीत्या कृतार्थी भवन् जानात्येव मनीक्षितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरिमित्याचष्ट तन्त्वां भजे आताम्रे चरणे विनम्रममतं हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्चायते इत्याभाष्य गिरं प्रतोष्य नितरां सच्चित्तगूढस्वयं सृष्टौ तं समुदैरय स भगवन् नुल्लासयोलाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते